श्रीगणेशाय नमः। अथ श्रीजगन्नाथाष्टकम्। कदाचित् कालिन्दी तटविपिनसङ्गीतकरवो मुदा गोपी नारी वदनकमलास्वादमधुपः रमाशम्भो ब्रह्म मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे। भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे। महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तस्सहजबलभद्रेण बलिना सुभद्रा मध्यस्थः सकलसुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे। कृपापारावाराः सजलजलदस्त्रेणिरुचिरो रमावाणी सौमः सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे। रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दयासिन्धुर्बन्धुस्सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे। परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे। न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवं न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे। हरत्वं संसारं द्रुततरमसारं सुरपते हरत्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे। श्री जगन्नाथ देवार्पणमस्तु। कदाचित् कालिन्दी तटविपिनसङ्गीतकरवो मुदा गोपी नारी वदनकमलास्वादमधुपः रमाशम्भो ब्रह्म मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे। भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे
दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तः सहजबलभद्रेण बलिना सुभद्रा मध्यस्थः सकलसुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे कृपापारावाराः सजलजलदस्त्रेणिरुचिरो रमावाणी सौमः सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दयासिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवं न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे हरत्वं संसारं द्रुततरमसारं सुरपते हरत्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे श्री जगन्नाथ देवार्पणमस्तु। कदाचित् कालिन्दी तटविपिन संगीतकरवो मुदा गोपी नारी वदन कमलास्वादमधुपः रमा शम्भो ब्रह्मा मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तः सहजबलभद्रेण बलिना सुभद्रा मध्यस्थः सकलसुरसेवावशरदो
जगन्नाथः स्वामी नयनपथगामी भवतु मे कृपापारावारास् सजलजलदस्त्रेणिरुचिरो रमावाणी सौमस् सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दयासिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवं न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे हरत्वं संसारं द्रुततरमसारं सुरपते हरत्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे श्री जगन्नाथ देवार्पणमस्तु कदाचित् कालिन्दी तटविपिन संगीतकरवो मुदा गोपी नारी वदन कमलास्वादमधुपः रमा शम्भो ब्रह्मा मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तस् सहजबलभद्रेण बलिना सुभद्रा मध्यस्थस् सकलसुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे कृपापारावारास् सजलजलदस्त्रेणिरुचिरो रमावाणी सौमस् सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे रथारूढो गच्छन् पथि मिलितभूदेवपटलैः
स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दया सिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवं न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे हरत्वं संसारं द्रुततरमसारं सुरपते हरत्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे श्री जगन्नाथ देवार्पणमस्तु। कदाचित् कालिन्दी तटविपिन संगीतकरवो मुदा गोपी नारी वदन कमलास्वादमधुपः रमा शम्भो ब्रह्मा मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तः सहजबलभद्रेण बलिना सुभद्रा मध्यस्थः सकलसुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे कृपापारावारास् सजलजलदस्त्रेणिरुचिरो रमावाणी सौमस् सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दया सिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो
जगन्नाथः स्वामी नयनपथगामी भवतु मे। न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवम् न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं। सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे। हर त्वं संसारं द्रुततरमसारं सुरपते। हर त्वं पापानां विततिमपरां यादवपते। अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे। श्री जगन्नाथ देवार्पणमस्तु। कदाचित् कालिन्दी तटविपिन संगीतकरवो मुदा गोपी नारी वदन कमलास्वादमधुपः रमा शम्भो ब्रह्मा मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे। भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे। महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तस्सहजबलभद्रेण बलिना सुभद्रा मध्यस्थः सकलसुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे। कृपापारावारास् सजलजलदश्रेणिरुचिरो रमावाणी सौमस् सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे। रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दयासिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे। परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे। न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवम् न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे। हर त्वं संसारं द्रुततरमसारं सुरपते
हरत्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे। श्री जगन्नाथ देवार्पणमस्तु। कदाचित् कालिन्दी तटविपिन सङ्गीतकरवो मुदा गोपी नारी वदन कमलास्वादमधुपः रमा शम्भो ब्रह्मा मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे। भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे। महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तस्सहजबलभद्रेण बलिना सुभद्रामध्यस्थः सकलसुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे। कृपापारावारास् सजलजलदस्त्रेणिरुचिरो रमावाणी सौमस् सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे। रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दयासिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे। परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे। न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवं न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे। हरत्वं संसारं द्रुततरमसारं सुरपते हरत्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे। श्री जगन्नाथ देवार्पणमस्तु। कदाचित् कालिन्दी तटविपिन सङ्गीतकरवो मुदा गोपी नारी वदन कमलास्वादमधुपः रमा शम्भो ब्रह्मा
मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तस्सहजबलभद्रेण बलिना सुभद्रामध्यस्थः सकलसुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे कृपापारावारास् सजलजलदस्त्रेणिरुचिरो रमावाणी सौमस् सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दयासिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवं न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे हरत्वं संसारं द्रुततरमसारं सुरपते हरत्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे श्री जगन्नाथ देवार्पणमस्तु। कदाचित् कालिन्दी तटविपिन संगीतकरवो मुदा गोपी नारी वदन कमलास्वाद मधुपः रमा शंभो ब्रह्मा मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे महाम्भोधेस्तीरे
कनकरुचिरे नीलशिखरे वसन् प्रासादान्तः सहजबलभद्रेण बलिना सुभद्रामध्यस्थः सकलशुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे कृपापारावाराः सजलजलदस्त्रेणिरुचिरो रमावाणी सौमः सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दयासिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवं न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे हरत्वं संसारं द्रुततरमसारं सुरपते हरत्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे श्री जगन्नाथ देवार्पणमस्तु। कदाचित् कालिन्दी तटविपिन संगीतकरवो मुदा गोपी नारी वदन कमलास्वाद मधुपः रमा शंभो ब्रह्मा मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तः सहजबलभद्रेण बलिना सुभद्रामध्यस्थः सकलशुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे कृपापारावाराः सजलजलदस्त्रेणिरुचिरो रमावाणी सौमः सुरदमलपद्मोद्भवमुखैः
सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दयासिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे न वै प्रार्थ्यं राज्यं न च कनकताम्भोगविभवं न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे हरत्वं संसारं द्रुततरमसारं सुरपते हरत्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे श्री जगन्नाथ देवार्पणमस्तु। कदाचित् कालिन्दी तटविपिन संगीतकरवो मुदा गोपी नारी वदन कमलास्वादमधुपः रमा शम्भो ब्रह्मा मरपति गणेशार्चितपदो जगन्नाथः स्वामी नयनपथगामी भवतु मे भुजे सव्ये वेणुं शिरसि शिखिपिच्छं कटितटे दुकूलं नेत्रान्ते सहचरकटाक्षं विदधते सदा श्रीमद्वृन्दावनवसति लीलापरिचयो जगन्नाथः स्वामी नयनपथगामी भवतु मे महाम्भोधेस्तीरे कनकरुचिरे नीलशिखरे वसन् प्रासादान्तः सहजबलभद्रेण बलिना सुभद्रा मध्यस्थः सकलसुरसेवावशरदो जगन्नाथः स्वामी नयनपथगामी भवतु मे कृपापारावारास् सजलजलदस्त्रेणिरुचिरो रमावाणी सौमस् सुरदमलपद्मोद्भवमुखैः सुरेन्द्रैराराध्यः श्रुतिगणशिखागीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे रथारूढो गच्छन् पथि मिलितभूदेवपटलैः स्तुतिर्प्रादुर्भावं प्रतिपदमुपाकर्ण्य सदयः दयासिन्धुर्बन्धुः सकलजगतासिन्धुसुतया जगन्नाथः स्वामी नयनपथगामी भवतु मे
परब्रह्मापीडः कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथः स्वामी नयनपथगामी भवतु मे न वै प्रार्थ्यं राज्यं न च कनकतां भोगविभवम् न याचेऽहं रम्यां निखिलजनकाम्यां वरवधूं सदा काले काले प्रमथपतिना गीतचरितो जगन्नाथः स्वामी नयनपथगामी भवतु मे हर त्वं संसारं द्रुततरमसारं सुरपते हर त्वं पापानां विततिमपरां यादवपते अहो दीनानाथं निहितमचलं निश्चितपदं जगन्नाथः स्वामी नयनपथगामी भवतु मे श्री जगन्नाथ देवार्पणमस्तु।